ये आकाशवाणी दिल्ली है। लीजिए सुनिए माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद। मम प्रियाः देशवासिनः, मन की बात इत्यनेन भवद्भिः सह सम्पृक्तिः भवद्भ्यः सर्वेभ्यः अपि शिक्षणं, देशवासिनाम् उपलब्धीनां ज्ञानम् इत्येतत् सर्वमपि वस्तुतः मत्कृते अत्यन्तं सुखदः अनुभवः। परस्परं संवादपरे एतस्मिन् क्रमे मन की बात इति कार्यक्रमस्य सपादैकशतम् अंकाः पूर्णतां गताः इति ज्ञानमेव न अभवत्। अद्य एतस्य कार्यक्रमस्य 26+100तमः अंकः अस्ति। अद्यतनं च दिनं विशिष्टमपि अस्ति। भारतस्य रिक्तभूतयोः विशिष्टयोः अद्य जयन्ती अस्ति। अहं चर्चां कुर्वन्नस्मि हुतिङ्गतस्य भगतसिंहस्य लता भगिन्याश्च। सखायः, हुतिङ्गतः अमर भगतसिंहः प्रत्येकं भारतवासिने विशिष्य देशस्य युवभ्यः कश्चन प्रेरणापुञ्जः अस्ति। निर्भयत्वं तस्मिन् स्वभावे समवायत्वेन आसीत्। देशार्थं स्वयं मृत्युदण्डनावाप्तेः पूर्वं भगतसिंहः आङ्ग्लशासकेभ्यः पत्रमपि लिखितवान् आसीत्। असौ तत्र अलिखत्, अहमिच्छामि यत् भवन्तः मया सह अथ मत्सदृशैः सह युद्धबन्धकवत् व्यवहरन्तु। अतः मास्तु अस्मभ्यं रज्जुगतं मृत्युदण्डनं। साक्षात् गोलिकाप्रहारेण हन्तव्याः वयम्। एतद्धि तदीयस्य अदम्य शौर्यस्य प्रमाणभूतं कथनम्। भगतसिंहवर्यः जनानां पीडाः प्रति अत्यन्तं संवेदनशीलः आसीत्। अथ तेषां च सहायतार्थां सर्वदा तत्परः भवति स्म। अहं हुतिङ्गतं भगतसिंहवर्यं प्रति आदरपूर्वकं श्रद्धाञ्जलिमर्पयामि। मित्राणि, अद्य लता मंगेशकरस्य अपि जयन्ती अस्ति। भारतीय संस्कृतौ संगीते च रुचिमान् कश्चन अपि जनः तस्याः गीतानि श्रुत्वा अमुग्धः स्थातुं न शक्नोति। तस्याः गीतेषु तादृशं सर्वविधं तत्त्वमस्ति यत् मानवीय संवेदनाः उद्वेलयति। देशभक्तिपराणि यानि गीतानि तया गीतानि तेभ्यः जनाः अत्यन्तं प्रेरिताः जाताः। भारतस्य संस्कृत्या सह तदीया गहन सम्पृक्तिः आसीत्। अहं लता भगिनीं प्रति सहृदयं स्वकं श्रद्धाञ्जलिभावं प्रकटयामि। मित्राणि, लता भगिनी याभिः महाविभूतिभिः प्रेरिता आसीत् तासु वीर सावरकरः अपि एका अस्ति। असौ तात्या इति पदेन तम् आकारयति स्म। सा वीर सावरकर वर्यस्य अनेकानि गीतानि अपि सुरबद्धानि अकरोत्। लता भगिन्या सह मम यः स्नेहबन्धः आसीत् स सर्वदैव अवर्तत। सा स्मृतिस्खलनं विना प्रतिवर्षं मत्कृते रक्षासूत्रं प्रेषयति स्म। अहं स्मरामि, मराठी सुगम संगीतस्य महता कलाकारेण सुधीर फडके वर्येण प्रथमतया लता भगिन्या सह मम परिचयः कारितः आसीत्। तदा अहं लता भगिनीं विज्ञापितवान् आसम् यत् भवद्गीतं सुधीरवर्येण सङ्गीतबद्धं ज्योतिकलशछलके इति गीतं मह्यम् अत्यन्तं रोचते। सखायः, मया सह भवन्तः अपि एतम् आनन्दम् अनुभवन्तु। कलश छलके, ज्योति कलश छलके, वे गुलाबी लाल सुनहरे रंग दल बादल के, ज्योति कलश छलके। मम प्रियाः देशवासिनः, नवरात्र पर्वणः एतस्मिन् काले वयं शक्तेः उपासनां कुर्मः। नारी शक्तेः उत्सवम् आचरामः। वयम् उद्योगक्षेत्रतः क्रीडा जगत् यावत्, शिक्षाक्षेत्रतः विज्ञानक्षेत्रं यावत्
किमपि क्षेत्रम् अवलोकयन्तु देशस्य पुत्र्यः प्रत्येकस्मिन् क्षेत्रे स्वकं ध्वजोत्तोलनं कुर्वत्यः सन्ति। अद्य एताः तादृशानि समाह्वानानि अपि सम्मुखीकुर्वन्ति येषां कल्पना अपि कठिना भवति। यदि अहं पृच्छेयम् अपि भवन्तः सततम् 8 मासान् यावत् समुद्रे वसितुं शक्नुवन्ति, अपि समुद्रे भवन्तः वेगसञ्चालितया नौकया 50,000 किलोमीटर मितां यात्रां कर्तुं शक्नुवन्ति। यात्रा अपि तदा यदा समुद्रे ऋतोः आनुकूल्यं दैवाधीनं स्यात्। एतादृशं किमपि कर्तुं बहुधा विचारयेयुः भवन्तः, परं भारतीय नौसेनायाः वीराभ्याम् अधिकारिणीभ्यां नाविका सागर परिक्रमावधौ एतत् साधितमस्ति। ते शौर्य दृढ संकल्पयोः अर्थं प्रस्तुतवत्यो। अद्य अहं मन की बात इत्यस्य श्रोतृभिः सह एतयोः द्वयोः शौर्य समन्विताधिकारिण्योः परिचयं कारयामि। एषा अस्ति लेफ्टिनेंट कमांडर पदासीना दिलना नामधेया, अपरा च लेफ्टिनेंट कमांडर पदासीना रूपा। द्वे अपि दूरभाषयन्त्रेण अस्माभिः सह युक्ते स्तः। प्रधानमंत्री: नमो नमः लेफ्टिनेंट कमांडर दिलना। नमस्ते श्रीमन् प्रधानमंत्री: नमस्कारः लेफ्टिनेंट कमांडर दिलना। नमस्कारः महोदय। प्रधानमंत्री: ननु मया सह अत्र लेफ्टिनेंट कमांडर दिलना अथ च लेफ्टिनेंट कमांडर रूपा उभे अपि युगपद् स्तः। लेफ्टिनेंट कमांडर दिलना रूपा च आम् महोदय उभे स्तः। प्रधानमंत्री: भवतीभ्यां नमस्कारः वणक्कं च। लेफ्टिनेंट कमांडर दिलना: वणक्कं श्रीमन्। लेफ्टिनेंट कमांडर रूपा: नमस्ते महोदय। प्रधानमंत्री: भवतु सर्वप्रथमं तु देशवासिनः भवत्योः विषये ज्ञातुकामाः स्युः, किंचित विज्ञापयताम्। लेफ्टिनेंट कमांडर दिलना: महोदय, अहं लेफ्टिनेंट कमांडर पदासीना दिलना नामधेया अस्मि। अहं च भारतीय नौसेनायाम् आपूर्ति प्रबंधन विभागे कार्यरता अस्मि। महोदय, अहं नौसेनायां 14,20 वर्षे दायित्वं प्राप्तवती। महोदय, अहं केरल राज्यस्य कोझिकोड नगरतः अस्मि। महोदय, मम पिता सेनायाम् आसीत् अथ च मम माता गृहिणी अस्ति। मम पतिः अपि भारतीय नौसेनायाम् अधिकारी अस्ति। महोदय, भगिनी च एनसीसी इत्यस्मिन् वृत्तिं करोति। लेफ्टिनेंट कमांडर रूपा: जय हिंद महोदय। अहं लेफ्टिनेंट कमांडर पदासीना रूपा अस्मि। अहं च नौसेनायां 17,20 वर्षे नेवल आर्मामेंट इंस्पेक्शन संवर्गे दायित्वं स्वीकृतवती। मम पिता तमिलनाडु राज्यतः अस्ति, माता च पुदुच्चेरीतः अस्ति। मम पिता वायुसेनायाम् आसीत्। महोदय, वस्तुतः रक्षा क्षेत्रे कार्यरुचिः प्रेरणा वा पित्रा एव मया प्राप्ता। मम माता च गृहिणी आसीत्। प्रधानमंत्री: अस्तु दिलने रूपे च भवतीभ्यां ज्ञातुकामः अस्मि भवत्योः सागर परिक्रमायाः अनुभव विषये। देशश्च श्रोतुकामः अस्ति। अहं च सदृढं विश्वसिमि यत् एतत् नास्ति सरल कार्यम्। अनेकाः बाधाः तत्र आगताः स्युः। विविध काठिन्यं सम्मुखीकृत्य पारम् आप्तं स्यात् भवतीभ्यां। लेफ्टिनेंट कमांडर दिलना: आम् श्रीमन्, अहं भवन्तम् एतस्मिन् सन्दर्भे विज्ञापयितु कामा यत् जीवनं महोदय एकवारमेव तादृशम् अवसरम् अस्मभ्यं कल्पयते यः अस्माकं जीवनक्रमं परिवर्तयति। महोदय, भारतीय नौसेनया भारत प्रशासनेन च समुकल्पिता एषा जलगता संसार यात्रा अस्माकं कृते अवसररूपा आसीत्। अभियानरूपायाम् अस्याम यात्रायाम् आवां प्रायः 4,40,000 किलोमीटर मितां यात्रां कृतवत्यौ। महोदय, 24,20 वर्षस्य अक्टोबर मासस्य 2 दिनाङ्के आवां गोवा राज्यात् प्रस्थाय मे मासस्य 29 दिनाङ्के प्रत्यागते। एतस्यां यात्रायाम् 38,200 दिनानि निर्गतानि। एषु च 38,200 दिनेषु नौकायाम् आवां 2 एव आस्ताम्। प्रधानमंत्री: साधु। लेफ्टिनेंट कमांडर दिलना: एतस्मै अभियान परायै यात्रायै वर्षत्रयं यावत् आवां सज्जताः कृतवत्यौ। नौकायनम् आरभ्य आपत् संपर्क यन्त्राणां सञ्चालनं, जलगतावगाहनम् अथ नौका सम्बद्धानां विविधानां समस्यानां समीकरणम्, आपच्चिकित्सादीनां सर्वेषां सम्भाव्य स्थितीनां प्रशिक्षणं भारतीय नौसेनया प्रदत्तम्। महोदय,
एतस्याः यात्रायाश्च सर्वतः स्मरणीयमंशम् अत्र वक्तुमिच्छामि। सः कालः यदा आवां भारतीयं त्रिवार्णिकध्वजं पॉइंट नेमो इत्यत्र उत्तोलितवत्यौ महोदय पॉइंट नेमो इत्येतत् विश्वस्य सर्वतः दूरस्थितमस्ति। ततः यदि सर्वतः समीपवर्ती कश्चित् जनः अस्ति तर्हि सः अन्ताराष्ट्रियान्तरिक्षकेन्द्रे उपस्थितः जनः भवति। तत्र च एकया सेल् बोट् इति नौकया प्रथमतया प्राप्तवत्यो भारतवासिन्यौ अथ एशिया द्वीपवर्ती व्यक्ति विश्वस्य च प्रथमप्राणित्वेन आवाम् एव स्वः। महोदय, एतत् हि अस्माकं कृते गर्वविषयः अस्ति। प्रधानमन्त्री बाढम् अनन्ताः शुभकामनाः भवतीभ्यां। लेफ्टिनेंट कमांडर दिलना। धन्यवादः महोदय। प्रधानमन्त्री भवत्याः सहयोगिनी अपि किञ्चित् वक्तुकामा। लेफ्टिनेंट कमांडर रूपा। श्रीमन्, अहम् एतत् वक्तुमिच्छामि यत् एतेन नौकायानमिति नौकायनेन विश्वस्य ये प्रदक्षिणां कृतवन्तः तेषां संख्या माउंट एवरेस्ट इति पर्वतस्य आरोहणकर्तृभ्यः अत्यल्पा अस्ति। अथ च वस्तुतः नौकया प्रदक्षिणाकर्तॄणां संख्या अन्तरिक्षगन्त्रीणाम् अपेक्षया अपि अतिन्यूना अस्ति। प्रधानमन्त्री भवतु, वस्तुतः एतादृश्यै साहसिक यात्रायै दलरूपेण कार्याचरणस्य आवश्यकता भवति। अथ तत्र दले तु केवलं भवत्यौ एव अधिकारिण्यौ आस्ताम्। कथं भवत्यौ एतत् साधितवत्यौ? लेफ्टिनेंट कमांडर रूपा। आम् महोदय, एतादृश्यै यात्रायै आवाभ्यां मिलित्वा परिश्रमः कृतः यथा लेफ्टिनेंट कमांडर दिलना इत्येषा उक्तवती। एतत् लक्ष्यं साधयितुं नौकायां केवलम् आवाम् एव आस्व तथा च आवामेव नौकायाः सन्धानकर्त्र्यौ यन्त्रज्ञे च आस्व। नौका निर्मात्र्याः, चिकित्सा सहायिकायाः, पाचिकायाः, स्वच्छता कर्मिणः, जलतावगाहनस्य दिक्सञ्चालिकायाश्च भूमिकाः आवाभ्यां विहिताः। एतत् सर्वं साधयितुं भारतीय नौसेनायाः महद्योगदानमासीत्। आवाभ्यां प्रत्येकं प्रकारस्य प्रशिक्षणं प्रदत्तम् अस्ति। वस्तुतः महोदय, आवां विगत 4 वर्षेभ्यः सहैव नौचालनं कुर्वन्त्यौ स्वः। परस्परम् उभयोः बलं दौर्बल्यं च सम्यग् रूपेण जानीवः। अतएव आवां सर्वान् कथयावः यत् अस्माकं नौकायाम् एकम् उपकरणं यत् कदापि निष्क्रियं नाभवत् तदासीत् आवयोः सामूहिककार्यम्। प्रधानमन्त्री भवतु, यदा वायुमानं प्रतीपमाचरति स्म, यतो हि सामुद्रिकसंसारं तु एतादृक् एव यत्र ऋतुज्ञानम् अनिर्वचनीयम्, तदा कथं भवत्यौ तां दुःस्थितिं व्यवहरतः? लेफ्टिनेंट कमांडर रूपा। महोदय, सकलयात्रायाम् अनेकानि प्रत्याह्वानानि आसन्। अस्यां यात्रायाम् अनेकानि प्रत्याह्वानानि आवाभ्यां सम्मुखीकृतानि। विशेषरूपेण दक्षिणमहासागरे वातावरणं सदा असमीचीनं भवति। आवां 3 चक्रवातान् सम्मुखीकृतवत्यौ। तथा च महोदय, अस्माकं नौकायाः दैर्घ्यं केवलं 17 मीटर् परिमितमस्ति। विस्तारः केवलं 5 मीटर् परिमितः अस्ति। कदाचित् तु कतिपयाः एतादृश्यः ऊर्मयः आगच्छन् यासाम् औन्नत्यं 3 भवनादपि अधिकमासीत्। महोदय, यात्रायाम् आवाम् अत्यधिकं घर्मम्, अत्यधिकं शैत्यं च सम्मुखीकृतवत्यौ। महोदय, अंटार्कटिकायां यदा आवां नौचालनं कुर्वन्त्यौ आस्तां तदा आवाभ्याम् 1 डिग्री सेल्सियस् परिमित तापमानं 90 किलोमीटर प्रतिहोरात्मक वायुप्रवाहश्च सम्मुखीकृतः। शैत्यात् रक्षयितुम् आवाभ्यां 6-7 स्तरात्मक वस्त्राणि धारितानि। सकलं दक्षिणमहासागरम् आवाम् एवमेव प्रकारेण 7 स्तरात्मक वस्त्रधारणेन कृतवत्यौ। कदाचित् अनिलचुल्ली माध्यमेन आवां स्वहस्तेभ्यः उष्णतां प्रदत्तवत्यः। महोदय, कदाचित् एतादृश्यः परिस्थितयः अपि समुत्पन्नाः यदा वायुप्रवाहः न भवति अथ नौयान गतिं निम्नीकृत्वा विप्लावनं भवति। महोदय, एतस्यां परिस्थितौ अस्माकं धैर्यस्य परीक्षा भवति। प्रधानमन्त्री जनाः ज्ञात्वा आश्चर्यान्विताः भविष्यन्ति यत् अस्माकं देशस्य पुत्र्यः एतादृशं महत्कष्टं समाह्वानरूपेण स्वीकुर्वन्ति। अस्तु, एतस्मिन् परिक्रमाक्रमे भवत्यौ विभिन्नदेशानपि गतवत्यौ।
तत्र भवत्याः अनुभवः कीदृशः आसीत्? यदा भारतस्य पुत्री द्वयं जनाः अपश्यन् तदा तेषां मनस्सु बहवः संवादविषयाः भविष्यन्ति एव। लेफ्टिनेंट कमांडर दिलना: सत्यं महोदय, अस्माकम् अनुभवः श्रेष्ठः आसीत् महोदय। 8 मासेषु वयं 4 स्थानेषु समातिष्ठन् महोदय। ऑस्ट्रेलिया, न्यूजीलैंड, पोर्ट स्टेनली, साउथ अफ्रीका इति महोदय। प्रधानमंत्री: प्रत्येकस्मिन् स्थाने सामान्यतः कियत् कालपर्यन्तं विरामः अभवत्? लेफ्टिनेंट कमांडर दिलना: महोदय, आवाम् एकस्मिन् स्थाने 14 दिनानि यावत् विरामं कृतवत्यौ महोदय, एकस्मिन्नेव स्थले। प्रधानमंत्री: एकस्मिन् स्थाने 14 दिनानि यावत्? लेफ्टिनेंट कमांडर दिलना: सत्यं महोदय। आवां विश्वस्य प्रत्येकस्मिन् क्षेत्रे भारतीय जनान् दृष्टवत्यौ। ते सक्रियाः, आत्मविश्वासपूरिताश्च सन्ति, ये हि भारतस्य गौरवं वर्धन्ते। आवाम् अनुभवं कृतवत्यौ यत् आवयोः सफलता अस्ति, तामेव तेऽपि स्वसफलतारूपेण स्वीकुर्वन्ति स्म। प्रत्येकस्मिन् स्थाने आवां भिन्नानुभवान् प्राप्तवत्यौ। यथा ऑस्ट्रेलिया देशे वेस्टर्न ऑस्ट्रेलियन पार्लियामेंट इत्यस्याः संसदः अध्यक्षः आवाम् आहूतवान्। एतेन आवयोः उत्साहवर्धनम् अभवत्। सहैव एषः आवयोः कृते गौरवक्षणमासीत्। यदा आवां न्यूजीलैंड देशं गतवत्यौ तदा माउरी इत्येते जनाः आवयोः स्वागतां विहितवन्तः, अथ भारतीय संस्कृतिं प्रति स्वसम्मानं प्रकटितवन्तः। महोदय, एकः महत्वपूर्णः विषयः अस्ति यत् पोर्ट स्टेनली इत्येषः दूरवर्ती द्वीपः अस्ति, यो हि दक्षिणामेरिकायाः समीपमस्ति। तत्र केवलं 500,300 संख्याकाः जनाः निवसन्ति। परं तत्र आवां लघुभारतं दृष्टवत्यौ। अत्र 45 संख्याकाः भारतीय जनाः आसन्, ये आवां स्वजनरूपेण स्वीकृतवन्तः तथा च गृहस्य अनुभूतिं कारितवन्तः महोदय। प्रधानमंत्री: अस्तु, देशस्य पुत्रीभ्यः भवत्यो किं सन्देशं प्रदातुम् एषिष्यतः, याः भवत्योः सदृशं किञ्चित् पृथक् कर्तुमिच्छन्ति? लेफ्टिनेंट कमांडर रूपा: महोदय, इदानीमहं लेफ्टिनेंट कमांडर रूपा वदामि। अहं भवतां माध्यमेन सर्वान् कथयितुमिच्छामि यत् कोऽपि जनः स्वहृदयेन परिश्रमं करोति तर्हि अस्मिन् संसारे किमपि असम्भवं नास्ति। भवती कुतः अस्ति, कुत्र जन्म अभवत् इत्यस्य न किमपि प्रयोजनं महोदय। आवयोः एषा इच्छास्ति यत् भारतस्य युवजनाः, महिलाश्च बृहत् स्वप्नान् पश्येयुः, अथ भविष्ये सर्वाः बालिकाः, महिलाश्च सैन्यबलेषु, क्रीडाक्षेत्रेषु, शौर्यकार्येषु च सम्मिलिताः भूत्वा देशस्य गौरवं वर्धेरन्। प्रधानमंत्री: दिलने रूपे, भवत्योः वृत्तान्तान् श्रुत्वा अहमपि रोमाञ्चस्य अनुभूतिं करोमि यत् कियत् बृहत् शौर्यं भवत्यो प्रदर्शितवत्यो। भवतीभ्यां मत्पक्षतः बहवः धन्यवादाः। निश्चप्रचमेव भवत्योः परिश्रमः, भवत्योः सफलता, भवत्योः उपलब्धयश्च देशस्य युवजनान्, युवतीश्च प्रेरयिष्यन्ति। एवमेव त्रिवर्णं ध्वजम् उत्तोलयताम्। भविष्यस्य प्रयासेभ्यः भवतीभ्यः मम अनेकाः शुभकामनाः। लेफ्टिनेंट कमांडर दिलना: धन्यवादः महोदय। प्रधानमंत्री: भूरिशः धन्यवादाः। वणक्कम, नमस्कारः। लेफ्टिनेंट कमांडर रूपा: नमस्कारः महोदय। मित्राणि, अस्माकं पर्वाणि, उत्सवाश्च भारतस्य संस्कृतिं जीवन्तरूपेण स्थापयन्ति। छठ पूजा इत्येतत् एकम् एतादृशं पावनं पर्व अस्ति यद्धि दीपावल्याः अनन्तरम् आगच्छति। सूर्यदेवाय समर्पितम् एतत् महापर्व अतिविशिष्टमस्ति। एतस्मिन् पर्वणि वयम् अस्तं प्रति गम्यमानाय रवये अर्घ्यं यच्छामः, तस्य आराधनां कुर्मः। छठ पर्व न केवलं देशस्य भिन्नक्षेत्रेषु आचर्यन्ते, अपितु सकले जगति अस्य पर्वणः सौन्दर्यं द्रष्टुं शक्यते। साम्प्रतम् एतत् पर्व वैश्विकोत्सवरूपेण परिवर्तयति। मित्राणि, अहं भवतः सर्वान् सूचयित्वा आनन्दमनुभवामि यत् केन्द्र प्रशासनमपि छठ पूजा इत्येतत् पर्वालक्ष्य एकस्मिन् बृहत् प्रयासे संलग्नमस्ति। भारतस्य केन्द्र प्रशासनं छठ महापर्व यूनेस्को इत्यस्य संघटनस्य इंटेंजिबल कल्चरल हेरिटेज लिस्ट इति सांस्कृतिक रिक्थसूच्यां सम्मेलयितुं प्रयासान् कुर्वदस्ति।
छठ पूजा इत्येतत् पर्व यदा यूनेस्को इत्यस्य संघटनस्य सूचनां सम्मिलितं भविष्यति तदा विश्वस्य नैकेषु क्षेत्रेषु जनाः अस्य पर्वणः भव्यतायाः दिव्यतायाश्च अनुभूतिं कर्तुं समर्थाः भविष्यन्ति। मित्राणि, कियत्काल पूर्वं भारतस्य केन्द्रप्रशासनस्य एतादृशैः प्रयासैः एव कोलकातायाः दुर्गा पूजा अपि यूनेस्को इत्यस्य संघटनस्य सूच्यां स्थानं प्राप्नोत्। अस्माकं सांस्कृतिकोत्सवाः वैश्विकपरिचयं प्राप्नेयुः इति अस्माकं प्रयासः, येन विश्वं तेषां विषये ज्ञास्यति, अवबोधयिष्यति, तेषु सम्मेलनार्थं च अग्रे आगमिष्यति। मित्राणि, अक्टोबर मासस्य 2 दिनाङ्के गान्धी जयन्तिः अस्ति। गान्धी महोदयः सर्वदा स्वदेशस्य वस्तूनां प्रयोगे बलं प्रदत्तवान्, येषु खादी इत्येतत् सर्वप्रमुखमस्ति। दुर्भाग्यवशात् स्वतन्त्रतायाः अनन्तरं खादी इत्यस्य प्रचलनं न्यूनत्वं गतं, परं विगतेषु 11 वर्षेषु खादी इत्येतत् प्रति जनानाम् आकर्षणम् अति प्रवर्धितम्। विगत कतिपय वर्षेषु खादी निर्मित वस्तूनां क्रयणे वृद्धिः सञ्जाता। अहं भवतः सर्वान् आग्रहं करोमि यत् अक्टोबर मासस्य 2 दिनाङ्के खादी निर्मितोत्पादः अवश्यमेव क्रेतव्यः। गर्वेण कथयितव्यम्, एतत् स्वदेशीयमस्ति। सामाजिकान्तर्जालपटलेषु #वोकल फॉर लोकल इत्येतेन सह लेखनीयम्। मित्राणि, खादी इत्येतेन सदृशम् अस्माकं हस्तकला क्षेत्रे अपि महत् परिवर्तनं द्रष्टुं शक्यते। अद्यत्वे अस्माकं देशे अनेकानि उदाहरणानि समक्षम् आगच्छन्ति, यानि स्पष्टं कुर्वन्ति यत् यदि परम्परायाः नवाचारैः सह योजनं भवति चेत् अद्भुताः परिणामाः प्राप्तुं शक्यन्ते। यथा एकम् उदाहरणं तमिलनाडु राज्यस्य याज नेचुरल्स इत्यस्य अस्ति। अत्र अशोक जगदीशन महोदयः, प्रेम सेल्वा राज महोदयश्च कॉर्पोरेट इति क्षेत्रस्य वृत्तिं त्यक्त्वा एकं नवं पदक्षेपम् आचरतः। एताभ्यां तृणानां कदलीफलानां च तन्तुभिः योग मैट इति आस्तरणानां निर्माणं कृतम्। औषधरङ्गैः वस्त्राणि रञ्जितानि। 200 संख्याकेभ्यः परिवारेभ्यः प्रशिक्षणं च प्रदाय तेभ्यः वृत्तयः प्रदत्ताः। झारखण्डस्य आशीष सत्यव्रत साहू महोदयः जोहार ग्राम ब्रांड इत्येतेन माध्यमेन जनजातीय वयनं परिधानानि च वैश्विकमञ्चे आनीतवान्। तस्य प्रयासैः साम्प्रतं झारखण्ड राज्यस्य सांस्कृतिकरिक्थम् अन्यदेशानां जनाः अपि जानन्ति। बिहारस्य मधुबनी मण्डलस्य स्वीटी कुमारी नामधेया सा अपि संकल्प निर्माणम् आरब्धवत्। मिथिला चित्रकलेति तया स्त्रीणाम् आजीविकायाः साधनं कृतमस्ति। अद्य 500 ग्रामवासिन्यः स्त्रियः तया सह सम्बद्धाः सन्ति। आत्मनिर्भरत्वस्य मार्गे च गच्छन्ति। साफल्यानाम् एताः सर्वाः गाथाः अस्मान् शिक्षयन्ति यत् अस्माकं परम्परासु आयस्य कियन्ति साधनानि निगूढानि सन्ति। यदि संकल्पो दृढः अस्ति तर्हि सफलता अस्मद्दूरं गन्तुं न पार्यते। मम प्रियाः देशवासिनः, केषुचित् दिवसेषु एव वयं विजयादशमी पर्व आचरिष्यामः। अस्य वर्षस्य विजयादशमी अन्यस्मात् कारणादपि अतीव विशेषा अस्ति। अस्मिन्नेव दिवसे राष्ट्रिय स्वयंसेवक संघस्य संस्थापनायाः 100तमः संवत्सरो वर्तते। 1 शताब्द्याः इयं यात्रा यादृशी अद्भुता अभूतपूर्वा च तादृशी एव प्रेरणादायिनी अपि। अद्यारभ्य 100 वर्षेभ्यः पूर्वं यदा राष्ट्रिय स्वयंसेवक संघस्य संस्थापना अभवत् तदा राष्ट्रमिदं 100 वर्षेभ्यः दास्य श्रृङ्खलाभिः निगडितमासीत्। शताब्दीनाम् अनेन दास्येन अस्माकं स्वाभिमानः आत्मविश्वासश्च गम्भीरं घातं प्राप्नुताम्। विश्वस्य सर्वप्राचीन सभ्यतायाः पुरतः आत्माभिज्ञानस्य संकटः संस्थाप्यते स्म। देशवासिनः हीनभावनया दुष्पीडिताः जाताः। अतः देशस्य स्वातन्त्र्येण सह इदमपि महत्वपूर्णमासीत् यत् देशः वैचारिकदास्यादपि मुक्तः स्यात्। एतस्मिन् अवसरे परमपूज्यः डॉक्टर हेडगेवार महाभागः अस्मिन् विषये चिन्तनं समारब्धवान्।
ततः अस्य भगीरथ कार्यस्य कृते असौ महाभागः 25,19विंशतिशततमे वर्षे विजयादशम्याः पावने पर्वणि राष्ट्रिय स्वयंसेवक संघस्य संस्थापनां कृतवान्। डॉक्टर महाभागस्य देहत्यागानन्तरं परमपूज्यः गुरुः राष्ट्रसेवायाः महायज्ञमिदं प्रवर्तितवान्। परमपूज्याः गुरवः उक्तवन्तः, राष्ट्राय स्वाहा, इदं राष्ट्राय, इदं न मम। अर्थात एतत् मम नास्ति, एतत् राष्ट्रस्य एव। अस्मिन् वाक्ये स्वार्थात् बहिः गत्वा राष्ट्रसमर्पणस्य भावो विद्यते। गुरु गोलवलकर महाभागस्य वाक्यमिदं लक्ष्य संख्याकान् स्वयंसेवकान् त्याग सेवयोः मार्गं प्रदर्शितवत्। त्याग सेवयोः भावना, अनुशासनस्य च शिक्षा इदमेव संघस्य वास्तविकं बलम्। अश्रान्तः अविरतश्च राष्ट्रिय स्वयंसेवक संघः शतवर्षेभ्यः राष्ट्रसेवायां सदा सक्तो वर्तते। अतएव अस्माभिः दृश्यते यत् यत्र कुत्रापि देशे प्राकृतिकी आपदा आगच्छति तत्र संघ स्वयंसेवकाः प्रप्रथमं गच्छन्ति। लक्षेभ्योऽप्यधिकानां स्वयंसेवकानां जीवनस्य प्रत्येकं कर्मणि, प्रत्येकं प्रयासे च राष्ट्रं प्रथमं, नेशन फर्स्ट इत्येषा भावना नितराम् अग्रे तिष्ठति। अहं राष्ट्रसेवायाः अस्मिन् महायज्ञे आत्मानं समर्पयन्तं प्रत्येकं स्वयंसेवकं प्रति शुभकामनाः समर्पयामि। मम प्रियाः देशवासिनः, आगामिनः अक्टोबर मासस्य 7 दिनाङ्के महर्षेः वाल्मीकेः जयन्ती भविष्यति। वयं सर्वे जानीमः महर्षिर्वाल्मीकिः भारतीय संस्कृतेः कियदाश्रयभूतः। महर्षिर्वाल्मीकिः एव सः यः अस्मान् भगवतो रामस्यावतार कथाः सविस्तरम् अभिज्ञापितवान्। स एव मानवतायै अद्भुतं ग्रन्थं रामायणं प्रदत्तवान्। सखायः, रामायणस्यायं प्रभावः तत्र निहितात् भगवतो रामस्य आदर्शकारणात् मूल्यकारणाच्च विद्यते। भगवद् रामः सेवया, समरसतया, करुणया च सर्वान् आलिङ्गितवान्। अतएव दृश्यते यन्महर्षेः वाल्मीकेः रामायणे रामस्य पूर्णत्वं मातरि शबर्यां निषादराजे च गच्छति। तस्मात् हे सखायः, अयोध्यायां यदा राममन्दिरस्य निर्माणं जातं तदा निषादराजस्य महर्षेः वाल्मीकेश्चापि मन्दिराणि तत्र विनिर्मितानि। निवेदयाम्यहं भवन्तं यद् यदा भवन्तः अपि अयोध्यायां रामललादर्शनं कर्तुं गच्छेयुः तदा महर्षेः वाल्मीकेः निषादराजस्य च मन्दिरयोः दर्शनं कर्तुं न विस्मरन्तु। मम प्रियाः देशवासिनः, कलायाः, साहित्यस्य, संस्कृतेश्च विशेषता एषा या न कश्चित् परिसरे बद्धा भवति। तयोः सुगन्धिः सर्वाः सीम्नः लङ्घयित्वा जनानां चेतांसि स्पृशति। इदानीम् अचिरादेव पेरिस् नगरे स्थितं सौन्ख् मण्डपा इत्याख्यं सांस्कृतिक संस्थानं स्वीयं 50 वर्षाणि प्राप्तवत्। अस्य संस्थानस्य भारतीय नृत्य प्रचाराय विशालं योगदानं वर्तते। अस्य संस्थानस्य स्थापना मिलेना साल्विनी इत्यनया कृता। सा कतिपयवर्षपूर्वं पद्मश्री सम्मानं प्राप्तवती। अहं सौन्ख् मण्डपा संस्थानेन सर्वान् सम्बद्धान् अभिनन्दामि। तेषां भावि प्रयासानां सिद्ध्यर्थं शुभाशंसाश्च ददामि। सखायः, अधुना अहं भवद्भ्यः 2 लघूनि ध्वनिपट्टिके सञ्चितश्रव्यं श्रावयामि। तयोः ध्यानं कुरुत। दयालुसित किंसितना मिनिहा कौरुंदो मसबंदे मिनिहा गन सोंदिने नैनु वेदो बिंद कुदुसितुवे दयालुसित किंसितना मिनिहा कौरुंदो मसबंदे मिनिहा गन सोंदिने। साम्प्रतं द्वितीयमपि शृणुत। மனிதன் மனிதனுக்காயில்லையே மற்றதுதான் இங்கு கவலைப்படும் கருணையுள்ளத்தில் பரவிடவே அன்பு செய்வாய் நீ என் தோழா. மனிதன் மனிதனுக்காயில்லையே மற்றதுதான் இங்கு கவலைப்படும்
करुणयुळ्ळत्तिल् परविडवे। मित्राणि, एषः ध्वनिः साक्षी वर्तते यत् भूपेन हजारिका महाभागस्य गीतैः जगतः विविधाः देशाः परस्परं कथं सम्बध्यन्ते। वस्तुतः श्रीलंका देशे अतीव प्रशंसनीयः प्रयासः जातः। तत्र भ्रातुः भूपेनस्य प्रख्यात गीतं मनुहे मनुहार बाबे इति सिंहली भाषायां तमिल भाषायां च तत्र स्थितैः कलाकारैः अनूदितम्। एतत् सम्बद्धमेव सञ्चित श्रव्यं भवद्भ्यः मया श्रावितमस्ति। कतिपय दिवस पूर्वम् असम प्रान्ते तस्य जन्म शताब्द्युत्सवे भागग्रहणाय मया सौभाग्यं लब्धम्। निस्सन्देहं स कार्यक्रमः स्मरणीयतमः जातः। मित्राणि, असम राज्ये यत्र भूपेन हजारिका वर्यस्य जन्म शताब्दी समारोहः प्रचलति, तत्रैव कतिपय दिवस पूर्वं दुःखदः कालोऽपि आगतः। प्रख्यात गायकस्य जुबीन गर्गस्य अकाल मरणेन जनाः शोकसिक्ताः। जुबीन गर्गः विख्यातः गायकः आसीत्, यः अशेषे देशे स्वीयमभिज्ञानं स्थापितवान्। असम संस्कृत्या समं तस्य अतीव आसक्तिः आसीत्। जुबीन गर्गः अस्माकं स्मृतिषु नित्यं स्थास्यति। तस्य च सङ्गीतं भावि सन्ततीनां हृदयानि मोहितुं प्रवर्तिष्यते। जुबीनः असम संस्कृतेः कोहिनूर इव प्रभासम्पन्नः आसीत्। स शरीरतः अस्माकं मध्ये नास्ति, तथापि स सर्वदा अस्माकं हृदयेषु स्थितः भविष्यति। मित्राणि, कतिपयेभ्यः दिवसेभ्यः पूर्वमस्माकं देशः एकं महाविचारकं चिन्तकं SL भैरप्पा महोदयमपि अत्यजत्। मम भैरप्पा महाभागेन समं वैयक्तिकः सम्बन्धः आसीत्। अस्माभिश्च विभिन्नेषु अवसरेषु विविधेषु विषयेषु गभीराः चर्चाः अपि कृताः। तस्याः कृतयः यूनां विचाराय दिशां प्रदास्यन्ति। कन्नड भाषायां तस्य रचनानाम् अनुवादाः अपि लभ्यन्ते। अस्मान् सः उपदिदेश यत् आत्मीयेषु मूलभूतेषु संस्कृतेश्च गौरवं कियन् महत्त्वं धारयति। अहं SL भैरप्पा वर्याय भावपूर्णां श्रद्धाञ्जलिं समर्पयामि। युवद्भ्यश्च तस्य रचनाः पठनीयाः इति मे निवेदनम्। मम प्रियाः देशवासिनः, आगामिषु दिवसेषु क्रमशः बहवः उत्सवाः प्रसन्नताश्च आगन्तारः सन्ति। प्रत्येकं पर्वणि वयं क्रय विक्रय कार्येषु बहुधा संलग्नाः भवामः। अस्मिन्नेव काले GST इति वस्तुसेवाकर धनरक्षणोत्सवः अपि प्रचलति। मित्राणि, वयं यदि एकं सङ्कल्पं कुर्मः तर्हि अस्माकम् उत्सवाः विशिष्टतराः भविष्यन्ति। यदि वयं निश्चयं कुर्मः यदस्मिन् अवसरे उत्सवाः केवलं स्वदेशी पदार्थैः एव आचरिष्यन्ते, तर्हि द्रक्ष्यन्ति अस्माकं महोत्सवाः शोभायुक्ततराः भविष्यन्ति। वोकल फॉर लोकल इत्येतत् क्रयकर्मणः मन्त्रं कुरुत। चिराय दृढसङ्कल्पं कुरुत। यत् वस्तुदेशे एव निर्मितं तदेव क्रेष्यामः। यत् देशीयैः जनैः उत्पादितं तदेव गृहं नेष्यामः। यत्र देशीय जनस्य परिश्रमः निहितः तस्यैव वस्तुनः उपयोगं करिष्यामः। यदा वयम् एवं कुर्मः तदा केवलं वस्तुक्रयणमेव न कुर्मः, प्रत्युत कस्यचित् कुलस्य आशां गृहं नयामः। कस्यचित् शिल्पिनः परिश्रमं सम्मानयामः। कस्यचित् युवा उद्यमिनः स्वप्नान् उड्डयन पक्षाभ्यां योजयामः। मित्राणि, उत्सवकाले वयं सर्वे अपि स्वगृहस्य संस्करणम् आरप्स्यामहे, किन्तु स्वच्छता कार्यं केवलं गृहपरिधेः अन्तर्गतं न भवतु। मार्गे, विपणौ, ग्रामे सर्वत्र स्वच्छता कार्यम् अस्माकं दायित्वं भवतु। मित्राणि, अस्माकं देशे अयं सम्पूर्णकालः उत्सवकालः भवति। दीपावली तु महोत्सवरूपेण प्रख्याता। अहं सर्वेभ्यः आगामिन्याः दीपावल्याः हार्दिकं शुभाशंसनं ददामि। तथापि पुनः पुनः वदामि, अस्माभिः आत्मनिर्भरैः भवितव्यम्। राष्ट्रं च आत्मनिर्भरं कर्तुमेव अस्माकं कर्तव्यम्। अस्य मार्गः केवलं स्वदेशिना एव प्रवर्तते। मित्राणि, मन की बात इत्यद्य एतावदेव। आगामिनि मासे पुनः नूतन कथाभिः प्रेरणाभिश्च समं मिलिष्यामि। तावत्पर्यन्तं भवतां सर्वेषां कृते मम शुभाशंसाः। बहु
धन्यवादः। अभी आप माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद सुन रहे थे। ये कार्यक्रम आकाशवाणी के दिल्ली केंद्र से प्रसारित किया गया।